ॐ गायत्र्यै नमः। आमेन्। तत्पित्रे यद्धितं पुण्यं सत्रं पुत्रस्य धीमहि तल्स्नेहो न प्रचोदयात्। Jesus Sahasranama is modeled on Vishnu Sahasranama. Various names and attributes of Jesus are windows that give glimpses of the eternal Word that became man and returned to the Father, becoming thus the light and way to God. Devout chanting of these holy names in Sanskrit is conducive to mystical experience. May God bless all those who listen to the prayerful chanting of these divine names. हितस्वर्गस्तते नाम पूज्यतां राज्यमश्नुतां यथा स्याते हितं स्वर्गे तथैव भवताद्भुवि देह्यद्याग्निकमन्नम्य पापन्नं शम्यतां त्वया यथास्माभिप्रमादान्न पाहित्रायस्व दुर्मतेः। अस्य श्रीयेषु सहस्रनाम महामन्त्रस्य अनुष्टुप् छन्दः श्रीयेषु देवो महाचार्यो देवता अक्षरश्चाव्ययः श्रीश इति बीजं मरियावल्सलपविरिति शक्तिः सच्चिदानन्दविग्रह इति परमो मन्त्रः त्रिंशद्रूप्यकविक्रीत इति कीलकम् मेषपाणिर्दयारूप इत्यस्त्रम् क्रूशयूपनिबद्ध इति नेत्रम् त्रिमूर्तिरेकमूर्तिरिति कवचम् अघण्टानन्तसन्तोष इति हृदयम् ईश्वरः सर्व ईशान इति ध्यानम् श्रीयेषु मिशिखा प्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् मातरं मरियां ध्यात्वा सुरसूनुं प्रणम्य च सहस्रं क्रिस्तुनामानि स्वर्गदानि जपाम्यहम् पापद्वान्दं हरन्दं नरततिशुभदं मुक्तिदं शान्तमूर्ते त्वद्भक्तानां हृदन्दं सततमपि मनां स्यार्दयन्तं जनानाम् क्रिस्तो ते क्रूशितं मे व्यधिकसुमधुरं दिव्यभावं महेश दुःखान्युल्पाट्य नित्यं मम पथितनुतां मङ्गलं मङ्गलात्मन्। जीवपन्था परं सत्यमरूपो नररूपवान् दारुपीठे मृतक्रिस्तुर्देवदूतवचो भवः अभिषिक्तश्च भूदेश सच्चिदानन्दविग्रहः अनादिदेवः सर्वज्ञो विरक्तो मर्यात्मजः पितृवाग्कृतदेहश्च पवित्रात्मज ऊर्जितः प्रपञ्चोपशमो नित्य सनातन उपाहृतः स्वयंभूश्वेतवस्त्राङ्ग सर्वासुनिलयो गृहः गोष्ठकोणे प्रसूतश्च कर्पडावेष्टितो नृपः अक्षरश्चाव्ययः श्रीशो मेषपालौखपूजितः त्रिभिश्च प्राच्य विद्वद्भिरुपदार्पणसत्कृतः
मर्यास्तन्यपायी च सत्यसाक्ष्यार्थमागतः शिशुमदां गोप्ता हेरोदातन्द्रकर्तनः कामप्रदः कान्दः कामिनी हृदयस्थितः मूढकामिन्यसम्प्राप्तो वरो धर्माविरुद्धधीः अजन्मासु जनानन्दो भविष्णुर्नरनायकः निरीहस्तारलक्ष्मा च ह्यजो जातो जनेश्वरः विश्वरूपो महारूपो मेषपालप्रजापतिः पशुपालप्रियप्रेष्ठ शिशुरूपः शिशुप्रियः अमृत्युर्मुक्तिदो मुक्तो मृत्युयज्ञो जिनप्रभुः नारायणोच्युतः सत्यधर्मपराक्रमः देवपुत्रो वचो योगी गरीलोषित ईशिता प्रवक्तृभिः पुरा दृष्ट कृतभेद्रेहतीर्थभूः यज्ञ इज्य स्वयं पूतो जातो यज्ञाय याज्ञिकः कायापूपकृशे बद्ध पाडितोरा स्वयं हुतः आदिरन्त्यश्च मत्यञ्च तारानाथः सतां पदिः तृषार्तक्षुदयाक्रान्त पावनः पापनाशनः ऋणहीनो नृणामाद्य पङ्गुना परिकीर्तितः अव्यक्तो व्यक्तरूपश्च प्राणेश प्राणदायकः सिद्धः सिद्धिमतां प्राप्य पुराणः पुरुषः परः सिद्धान्तिनामग्रयायी सर्ववित् सर्वलक्षणः भवो भवार्तिसंहर्ता स्तवनाप्यायितक्षमी उर्वीपापविनाशार्थी मुक्तशोणितविग्रहः परीशपरिषच्छत्रु शास्ता शास्त्रविशारदः शास्त्रमूर्तिर्महातेजा भक्ता भक्तसमानधीः पापत्युत्पापिनां बन्धु कुलडारक्षकः शमः पापिनीतापसंहारी पापिवेश्मकृताशनः धर्मज्ञो धर्मिणां नेता लोकक्षेमाय दीक्षितः कृतधर्माधर्मलेभ्य पितृकर्मपरायणः सर्वशक्तः सदा स्तव्यस्तमोभिरपराजितः स्वकुलेन परित्यक्तः स्वामी सर्वजगत्पतिः जगद्धाता जराहीनो जयी जर्जरिताङ्ककः जागर्ता जातरूपत्तिड् यादुधानजितीन्द्रजित् जालिकानां सखा बन्धुरनन्दो विश्वदक्षिणः शरण्यस्तारणस्तीर्थ पोषामेषगणाधिपः संयमी वश्य वाक्स्थूल कूटस्थः सात्विकः शुचिः गुणवांस्त्रिदशाध्यक्षो नारीचित्तविदारणः ईश्वरो जीसशेषान इतिहासप्रवर्तकः स्थविष्ठ सर्वतो भद्र पक्षाघातहरोऽभिषक् योहनस्नबिदो वाग्मी चत्वारिंशद्दिनव्रतः शुभ्रमेघावृतः सेव्यो मेघनिस्वनकीर्तितः कैवर्तशिष्यकानायां मातृयाज्ञाप्रपूरकः दम्पत्याराधितो दान्तो दाम्पत्यस्थापको गुरुः ईशमन्दिररक्षेच्छु दुर्वणिगणशासनः कपोतमोचकः शुद्ध स्ताडिनीहस्तवान् प्रभुः अधर्मशत्रुधर्मार्थी दुष्पुरोहितभर्त्सनः आत्मालयप्रवक्ता चाप्यात्मतत्त्वप्रकाशकः गुणाकारो गुणकरो गुणप्रणयवर्धनः
पितुरेकात्मजः पुत्र शिष्यसाक्ष्यस्वसाक्षिकः समर्या स्त्री समुत्कृष्ट कथा दृष्टान्तवाचकः दुर्व्ययुदन्तवक्ता च दयालुप्रेषितप्रमा वक्ता विवेक्ता सद्वार्त स्त्रादविश्वो महामनाः गिरिप्रभाषको भर्ता दरिद्राणां सखावशी शताधिपजनत्राता विश्वासेन वशीकृतः निष्कामकर्मकृद्योगी विश्वप्रख्यो विकस्वरः आर्तत्राणोत्सुकश्रेष्ठ पितृसाक्ष्यपितामहः आप्तबन्धुर्निर्विकारो गुप्तबन्धुर्गुणोत्तरः अपोपवर्धनकर्ता भक्ष्यदाता शरीरभृत् उद्यद्भानुसहस्राभो निर्लेपो नित्यनिर्मलः मत्स्यसंवर्धको मत्स्या जीवानां सुगतः सुहृत् प्रवासी दुष्टकामघ्नो विप्रयुक्तसुहृद्वरः विदितो विदितादन्यो विदिशो व्यापनो विभुः मित्रगेहगमिष्णुश्च मित्रकार्यदुरन्तरः द्राक्षारसरसज्ञश्च क्षीपवृन्दस्य रक्षिता वेदाकारो निराकारो जयिष्णुर्वायुवाहनः जीवज्योतिर्जगद्दीपो दुर्गमो दुर्लभोजितः दुर्जयः करुणाशाली दूतो दुःस्वप्ननाशनः सर्वस्य कर्ता नाथश्च सर्वस्य शरणं शमी व्योमस्थो भूस्थितो नादो भोगसंविन्निरामयः नव्यनीतिप्रवक्ता च समुद्रोर्मिप्रशासनः समः सनातनः सर्गः समुद्राधिपतिः सुधीः प्राणप्राणेश्वरप्राप्य पारोपारपराश्रयः पङ्गुमित्रं परं मित्रं पङ्गेनान्त्यचिकित्सकः सुहृदे सुमतिपुण्यो मेषशावक ईडितः सन्मार्गचरणक्षेम पुण्यमूर्तिरमूर्तिमान् श्रीकर श्रीधरः सत्ता तुष्टकुष्ठविनाशनः श्रीपति श्रीविभावज्ञो भक्तिमान् भक्तवत्सलः सुकर्मण्यः सुदस्तुत्य कानीनश्च विवर्धनः अन्तर्वाणिर्मनोहारी हृष्टचेदा बहुप्रदः भूतो भावी भवंश्चैव वशित्वेशित्वसिद्धिमान् पवित्रं मङ्गलं धाम प्राप्तिप्राकाश्य संयुतः सङ्कल्पशान्तिदशान्त शास्त्रकृच्छासितापरः सहिष्णुर्भूस्तिदीक्षाभूर्विधाता विबुधेश्वरः आत्मा रामो तुलो विज्ञो विधवा पुत्रजीवनः विधवोपायनात्तुष्टो वैदिको ज्ञानमुत्तमम् मोक्षदो मोदनो मुक्तिर्भुक्तिर्भूतिः परागतिः अगदीनां गतिः साक्षी निर्विशेषश्च निःस्पृहः ज्ञानगम्यः स्वयं जातो ज्ञानभृमीनलक्षणः ज्ञानरूपो महादेवो ज्ञानसारकृशध्वजः निर्गुणो निष्कळः सूक्ष्म सुव्रतः सुष्ठुभाषणः समीरणः समाहर्ता यातसाम्पतिरग्रिमः अमिताभो महायज्वा हुदनैजकलेबरः हुदं च हुदभुक् साधु पापशोषणदीक्षितः तपस्वी तापसः सिद्धिर्द्वयातीतो विवर्तकः अद्वितीयः परं तेज स्रष्टाराध्यो युगाधिपः
ऋषिप्रोक्तो यदि प्रीतो नेति नेत्युपलक्षितः करणं कारणं कर्ता क्रमः कर्म विचक्षणः कारुपुत्रो देवसूनुरणीयानात्मकः स्थिरः अतीन्द्रियो महात्यागी महामायो महाबलः प्रथितात्मा प्रथुः सूक्ष्मो महाचार्यो विशोधनः विश्वकर्मा विराड्रूप प्रथितः शिक्षको व्रती अदोषः केवलः पूर्णो निदानं सिद्धिसाधनं सत्कर्ता सत्कृतः स्निग्धो विश्वदृग्विश्वभुग्विदिः कालो कालक्रियाध्यक्ष काम्यः कल्पान्धगोधिपः कालकालः कुलोद्धर्ता चैकः कुन्दविदारितः वीतशोको वियच्चारी वनवासी वनेश्वरः सुप्रसादप्रसन्नात्मा गिरीशखरवाहनः भिन्नरूपो रूपदाता तमस्तोमनिवारकः वाचो युक्तिपडो वक्ता चार्पितो नर्पितः पिता सर्ववेदान्तसंवेद्य सर्ववेदप्रभावनः धूर्तपुत्रकदाख्यायी दीनबन्धुर्दुरन्दरः गोचरो गोचरस्तव्य शत्रुजिच्छत्रुतापनः ऋषीवलप्रियप्रेयान् पर्जन्यपवनो नलः श्रुतिदाता श्रुतिप्रोक्तो वागीशो वाक्पतिस्वरः अधिकार्यात्मतत्त्वार्थी सजातीयविलक्षणः ब्रह्मात्मैक्यप्रभक्ता च विजातीयो महाप्रभुः तार्किकस्तत्त्वदर्शी च तत्त्वं तत्त्वार्थबोधकः विशुद्धात्मा विधेयात्मा वेत्ता वेद्यो गणेश्वरः ऋद्धिर्महो महीभर्ता कविसूक्तिः सुरारिजित् एक्लेस्यास्तापगोद्राक्षा माध्वीकृतजलोऽखिलः अविद्यानावृतो मार्ग सन्न्यासी सिद्धितो नयः विज्ञेयो विश्वविख्यातो ज्ञानभक्तिप्रदः सुरः मादामानं मदिश्चैव व्याहृति प्रणवपणः अखण्डानन्दसन्दोह सत्यसाधुभिरादृतः समुत्कृष्टः सुरज्येष्ठो मानी मेघगभीरवाग् अग्रणीरत्पुदोद्भूतो विश्वभर्ता विमोचनः अचिन्त्यश्चानघो जेता ज्ञानगम्यो महेश्वरः धार्मिको धर्मसन्देष्टा नियन्ता नीतिपालकः शरणं शान्तिमान् शर्म शान्तिदकृतलक्षणः वैदुष्यं विदुषामाद्य श्रुत्याकरसमुद्भवः अमरः शास्त्रसंवादी बालो वैदिकमानितः कपोतावासितक्रिस्तु शत्रुस्नेही महामनाः प्रेमप्रमाणदप्रेष्ठो मृदुभाषी मनोरमः निर्ममो निरहङ्कारो ब्रह्मवित्पुष्करेक्षणः समगेहवनक्षन्दा सात्विकः सर्वलक्षणः उपोषित उपास्यश्च मरुस्थापितपन्नगः सर्वभूतहितो हेतु सर्वक्ष्वेडविमोचनः बोधाभिधः समाराध्य प्रत्यगात्मा विधायकः प्रजापालप्रजातन्तु प्रजादुरितवारणः दीनाश्रयस्त्रिकालज्ञ त्रैलोक्यप्राणिनां प्रियः दीनबन्धुर्दया सिन्धुरक्रियो विरजामहान् जयन्तो जगदामाद्यो भूतानामागतिर्गतिः
अविद्यान्त्यहरो भानु पूर्णानन्दमहार्णवः ब्रह्मस्थितो ब्रह्मभूतो ब्रह्मज्ञलक्षणः ब्रह्माण्डसूर्ब्रह्मयज्ञश्च ब्रह्मण्यनिषूदनः गुणीगूढचरस्तम्भः स्थावरो जङ्गमस्तथा मनस्वी माननीयश्च जितचित्तोऽथ तैजसः भूरिभूतिप्रदो भूमा लोकातीतः सुखाश्रयः अघोरः शान्तचित्तश्च वीतदुःखो विभूषितः आदिदेवो युगादिस्थः प्रथमो भानुभासुरः वल्लभप्रवरो धीरो योगी योगिजनाश्रयः विमुक्तश्च विमुक्तात्मा विश्ववन्द्यो विचिन्तितः पण्डितपादचारी च शङ्करश्चिन्नसंशयः आदित्यो नरवृत्तज्ञो विश्वकृद्विश्वपालकः प्रस्तरीकृतसीमो न सावूलाख्यप्रकर्षकः परं ज्योतिः परं धाम प्रतिमा प्रकटाकृतिः प्रत्ययप्रीतिदाता च राजराजो जगत्पतिः अकिञ्चनप्रियो होता सुफलार्थी सुकीर्तितः योगीन्द्रो योगयुक्तात्मा ज्ञानी ज्ञानघनो गुरुः प्रलोभनादिवर्ती च महेश्वासो महीधरः लोकबन्धुर्लोकनाथ सद्गुरुर्देशिकोत्तमः सद्भूतिः सकृतिश्रीत सद्गतिः सत्प्रपूजितः आर्तानामार्तिहन्ता च पुण्यफलप्रदः ज्ञानदाता त्रिलोकेशो ज्ञानरूपोष्मवर्षकः विशिखामोससाक्षेष्ठो मानहा विजितेन्द्रियः परमार्थपरिप्रेक्ष्य पापघ्नशुद्धविग्रहः पापहारी गभीरात्मा कर्मशूरकृतागमः मेषपाणिर्दयारूप उदारः समदर्शनः फरवो सैन्यसंहर्ता ज्योतिश्छायात्ममेखदः शिवाकारः शिवः शम्भुर्निगमागमनिश्चितः अमर्त्यो जन्महीनश्च सवितारविलोचनः मनोहरो महानन्द सद्रूपः साधुतोषकः चिद्रूपश्च स्वप्रकाशो निर्दोषप्रीतिवर्धनः अवधूतो नित्यमुक्तो गुहो गुह्यतमः श्रुतः वक्त्राख्यानप्रवक्ता च श्रीमान् श्रीर्भास्करद्युतिः समष्टि सर्वदेवेश समदुःखः सुखः सुखी कामाप्तिश्च महातेजा मायामयकळेबरः दशशासनदो भर्गो मेघगर्जनलक्षितः नित्यशुद्धो नित्यबुद्धो नित्यशान्तिर्निरञ्जनः मनोमयो मदद्वेषी विज्ञातो गर्वनाशनः सोळमज्ञानदो बुद्ध समदर्शी समञ्जसः कुब्जा वैरूप्यहर्ता च रक्तस्रावहरोऽभिषक् असृष्ट सर्वभूतस्थ शिष्यसम्बल्प्रतिष्ठधीः मृतमित्रविलापी च लासरप्राणदायकः मित्रत्राणो सुखो मैत्री मित्राय प्राणदायकः विनीतो मे विनीपाल इष्टार्थ्योदिक्त ईशनः प्रेरकप्रेरितपुण्य पुरुहूतप्रभञ्जनः गिरिष्ठो गगनो नेता लघिष्ठो लब्धलक्षणः वाक्मात्रभक्षणो व्यग्र
प्रचण्डानिलशासनः निजवाञ्छापरित्यागी पितृवाञ्छाप्रपूरकः असिधारणरुष्टश्च कृत्तकर्णसुखप्रदः शत्रुहस्तार्पितकल्य पातितारिरदूषणः प्रणम्यश्चाभिवाद्यश्च नित्यकल्याणसंश्रयः अनुगृहपरो जिष्णुर्जीवापूपो जपार्चितः रक्तरूषितसर्वाङ्गो वन्दारुदतिसेवितः पूपीकृतात्मगात्रश्च आसवीकृतलोहितः वेदोत्थपानपात्रश्च व्यथितो हविरेव च लोकक्षेमकरकर्ता रागद्वेषविनाशनः चराचरात्मा सूक्ष्मात्मा देवमर्त्यगणाश्रयः त्रिमूर्तिरेकमूर्तिश्च त्रिवारं शिष्यगर्हितः त्रिविक्रमस्त्रिकालज्ञ स्त्रातात्रासितदानवः त्रिंशद्रूप्यकविक्रीतो विशोको विधिपूजितः दर्शितो दुष्टशिष्येण कैतवाचुम्बितोऽचलः आगतः सर्वगो नित्यो रक्तो रक्तीकृतासवः सिद्धार्थः सिद्धसङ्कल्प सर्वेशः सर्वदर्शनः सिद्धमण्डलमध्यस्थ पापारण्यमहानलः भवदावस्तुधावृष्टिर्भक्तजातकतर्पणः बाधापहा च निष्कर्मो बुधो निर्वासनप्रधीः सुरूपो बहुरूपश्च सर्ववित्सर्वभावनः रक्तस्वेदशिलाशायी सुखी दुःखविमोचनः वन्दारुवन्दितो भक्तो वश्यपापविनाशनः यहूदराजप्रवरो नासरत्तीयको मुनिः कृतक्षालनशिष्याङ्घ्रिर्मायालङ्घनकोविदः तुर्यो दूरितपापश्च स्थितप्रज्ञो निरिन्धनः सर्वकृत्सर्वभूतेषु दीर्घहृद्दैन्यतारणः दिव्यो द्वादशशिष्याढ्यस्तस्करस्य प्रमोचकः दुरासवरसोद्विग्न उच्चैरुत्कृष्य संस्थितः दावीदीयकुलोत्तंसो राजर्षिप्रवरः पुमान् अविदा सर्वशक्तश्च पुण्यकीर्तिरनामयः क्षिप्तवस्त्रो भग्नमूर्तिर्निर्वैरो भडताडितः भूतपित्रा परित्यक्तो मर्त्यपापौखकृन्दनः क्षितीशक्षददेहश्च पाधेयं शान्दितः श्रमः ऊर्ध्वगस्थोपलब्धार्तो निष्कलो नियतक्षमी सुवर्णस्वर्णपात्रस्थ कषाहतिपरीक्षदः कण्डकापीडशीर्षश्च सर्वभूतगुहाशयः अनाद्यन्तो प्रमेयश्च निर्वाणं परमं पदम् उद्धानमुज्ज्वलस्थाणु सत्यप्रज्ञानविग्रहः आत्मन्येवात्मना तुष्टो दातानन्दो दयार्द्रधीः ऊषरावृष्टपूपश्च सत्यवागखमर्षणः क्षतदेहो महाभाग करुणारससागरः शूलविच्छिन्नवक्षाश्च शुभाङ्गपितृशाखिदः सैन्धवारूढदिव्याङ्गो गोविन्दः पुरुषोत्तमः महात्यागेन सम्पूज्य कार्यकारणवर्जितः सर्वराष्ट्रादृतो देव सर्वराष्ट्रप्रघोषितः सर्वदर्शी सदा तुष्ट सर्ववेदोपबृंहितः क्रूशयोपनिबद्धश्च क्रूशेन त्रादभूतलः क्रूशे मृतः सुरो येषु क्रिस्तुराम्नाय लक्षणः कीलाङ्गितपदक्रिस्तुर्मुद्राभञ्जक उत्थितः शिष्यस्नेही च शिष्यस्नश्छिन्नवक्षा बहुश्रुतः खिन्नशिष्यौखसंद्रष्टा
शिष्यशोकविनाशनः सर्वगामी सुसंवेद्यो नामरूपविवर्जितः अनपेक्षः सुरज्येष्ठो निर्द्वन्द्वो निर्जितेन्द्रियः आत्मचक्षुरमेयात्मा निराकारो निराश्रयः सदाधारो निराधारो भगवान् भासुराम्बरः परानन्दः सार्वभौमो मर्यावत्सलपविः ऋजुश्च सुमुखो नाख्य कृपालुः परमेश्वरः अनादिनिधनो भूमा व्यक्तो युक्तप्रभोत्तरः स्वर्गारूढः स्वस्तिकृच्च जीमूदस्यन्दनो हरिः मृदोत्थितो बृहत्तेज सिद्धिदः क्रिस्तुरुन्नदः संविभागासनपित्रा पितृमान् प्रीतमानसः इष्टिश्चापीष्टिकारश्च नवीनपेसहाशनः मोक्षद्वारम् प्रजाबीजम् सर्वलोकसुखावहः स्मिताननः सुवासाश्च सर्वयोगिगुहाशयः देवानामपि देवश्च कारणानां च कारणम् सर्वसाधुसमाराध्य सुपरिच्छेदकोन्दिमः सुपरिच्छेदकोन्दिम ॐ नम इति आमेन्। भक्तियुक्तमधीयान इमं क्रिस्तुस्तवं नरः लभते परमानन्दं तस्य शिष्यगणैः सह ये पठेयुरिदं सूक्तं योगक्षेममभीप्सवः सर्वदिष्टानि सम्प्राप्य सिद्ध्यन्ति परमां गतिम् सर्वकामान् सुखं सर्वं प्राप्नोत्यस्य सुगायकः श्रोतारोऽस्य तु धन्याश्च श्रवणे कृतनिश्चयाः विलयः अद्वैतमच्युतमनन्दमनाद्यमीशं क्रिस्तुप्रभुं पितृसमं दिविदस्तिवांसं शुद्धात्मदं निखिलसत्त्वगुणप्रकर्षं मोक्षप्रदं निगमवर्णितमाश्रये त्वाम् क्रिस्तुस्वरूपममलैर्मुनिभिः प्रसेव्यम् आनन्दमूर्तिमखिलेश्वरमेषु देवम् सच्चिन्मयं मनुजपावदुरां वहन्दं बुद्धीन्द्रियात्ममनसा सततं प्रणौमि विज्ञाय विश्वस्थितियोऽत्र पितापि तस्मिन् नित्यं वसे दितिवचः शरणं प्रभो मे देवप्रसीद तव राज्यमवाप्तु कामश्चोरो यथाहमधुना स्मर मां महेश।